हरि ओम। दे देहि सौभाग्यम आरोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसोजहि। उपस्थिताः विद्वांसः अस्मिन् गणे ये नियोजिताः सन्ति, अस्मिन् गणे ये आत्मानं नियोजयन्ति तेषां समेषामहं हृदयेन पूर्वं स्वागतं व्याहरामि। अथ च यथा भवन्तः जानन्ति यदद्य नागपञ्चमी इति तिथि वर्तते, अतः नागपञ्चम्याः सर्वेषां हार्दिक्याः शुभकामनाः। एतदनन्तरं अस्मिन् गणे ये ज्येष्ठाः सन्ति तेषां तान् ज्येष्ठान् प्रणम्य अहं स्वकीयं विषयमद्य उपस्थापयामि। यथा मया स्मर्यते यद् गतसप्ताहे अकथितञ्च इति सूत्रस्य व्याख्यानं प्रचलितमासीत्, किन्तु सम्पूर्णस्य सूत्रस्य व्याख्यानं नैव जातं, किञ्चित् अवशिष्टमासीत्। अतः अद्य अवशिष्टं विषयम् आश्रित्यैव ग्रन्थस्य अध्यापनं कारयामि च। तत्र अवशिष्टमासीत् यद् ब्रजम् अवरुणद्धि गाम् इत्यतः एव अवशिष्टमासीत्। अतः ब्रजम् अवरुणद्धि गाम् इत्यत्र देवदत्तः ब्रजं गाम् अवरुणद्धि। अत्र हि रुधधातोः अव उपसर्गक रुधधातोः अर्थः विद्यते निर्गम प्रतिबंधपूर्वक यत्किंचित् अधिकरणक चिर स्थित्यनुकूलो व्यापारः। यदा औपसर्गकरुधधातोः अयमर्थः स्वीक्रियते यद् निर्गम प्रतिबंधपूर्वक यत्किंचित् अधिकरणक चिर स्थित्यनुकूलो व्यापारः, तदा व्यापारजन्यं यत् फलं विद्यते चिर स्थितिः, सा च चिरस्थितिः कुत्र चिरस्थिति विषयत्वेन चिरस्थिति फलरूप इच्छा उद्देश्यत्वेन विवक्षितमस्ति गोपदार्थः, गो इति पदम्। अतः गोपदस्य कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण जायते। एतदनन्तरं यथा भवन्तः सर्वे जानन्ति यद् कर्तृद्वारा अथवा कर्मद्वारा क्रियायाः यः आधारः भवति, संयोगसम्बन्धेन कर्तुः अधिकरणम् अथवा संयोगसम्बन्धेन कर्मणः यद् अधिकरणं भवति तत्र भवति तस्य भवति अधिकरणसंज्ञा। अधिकरणत्वाच्च अत्र सप्तमी विद्यते। तो तत्र यः देवदत्तः विद्यते सः देवदत्तः निर्गम प्रतिबंधपूर्वक चिरस्थित्यनुकूलो यः व्यापारः तद् व्यापारस्य आश्रयः विद्यते देवदत्तः। तस्य देवदत्तस्य संयोगसम्बन्धेन आश्रयः विद्यते व्रज इति। अथवा निर्गम प्रतिबंधपूर्वक चिरस्थित्यनुकूलो व्यापारः यः धात्वर्थः तद्धात्वर्थजन्यं यद् फलं चिरस्थितिरूपं फलं तस्य फलस्य आश्रयः गोः इति। तस्य गोः अधिकरणं विद्यते व्रज इति। अतः कर्तृद्वारापि अधिकरणं विद्यते, कर्मद्वारापि आश्रयः विद्यते व्रज इति। अतः व्रजपदार्थस्य ब्रजपदस्य अधिकरण संज्ञा प्राप्ता, अधिकरणत्वाच्च सप्तमी प्राप्ता। ताम तस्याः अधिकरण संज्ञायाः यदा विवक्षा न क्रियते, किन्तु विवक्षां विनैव अधिकरण संज्ञायाः विवक्षां विनैव यदा कर्मत्वेन विवक्षा क्रियते तदा अकथितञ्च इत्यनेन सूत्रेण ब्रजपदस्य कर्म संज्ञा भवति, अथ च कर्मत्वात् तत्र द्वितीया भवति। एवमेव अग्रिमं वाक्यं विद्यते माणवकं पंथानं पृच्छति।
पृच्छति। पृच्छ धातोः अर्थः जिज्ञासानुकूलो व्यापारः। तो देवदत्तः माळवकं पन्थानं पृच्छति। पृच्छ धातोर्विद्यते जिज्ञासानुकूलो व्यापारः। जिज्ञासा किम विषयणी जिज्ञासा, तो मार्ग विषयणी जिज्ञासा। अतः जिज्ञासा जिज्ञासानुकूलो व्यापारः इत्यत्र व्यापारजन्यं यद् जिज्ञासारूपं फलं तस्याः जिज्ञासायाः विषयता संबंधेन आश्रयः विद्यते। कः इति पथिन इति। अतः पथिन पदार्थस्य पथिन पदस्य कर्म संज्ञा भवति कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण। अथ च सा एव जिज्ञासा माळवकेऽपि विद्यते। किन्तु माळवके या जिज्ञासा विद्यते सा जिज्ञासा तु माळवके समवाय संबंधेन विद्यते। अतः एका एव जिज्ञासा पथिनी मार्गरूपार्थे अर्थात पथिन शब्दे विद्यते, सा एव जिज्ञासा च माळवकेऽपि विद्यते। किन्तु भेदः अयमेव यद् पथिन शब्दे या पथिन पदार्थे विषयता संबंधेन सा जिज्ञासा विद्यते, अथ च माळवक पदार्थे समवाय संबंधेन जिज्ञासा विद्यते। एकश्च नियमः यद् फलतावच्छेदक संबंधेन यः फलाश्रयः भवति तत्सैव कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्म संज्ञा। अत्र फलतावच्छेदक संबंधः विषयता संबंधः, तेन संबंधेन जिज्ञासारूपस्य फलस्य आश्रयः विद्यते पथिन इति। अतः पथिन इत्यस्य कर्म संज्ञा कर्मत्वाच्च द्वितीया। माळवक शब्दे यद्यपि सा जिज्ञासा समवाय संबंधेन विद्यते, समवाय संबंधः अत्र फलतावच्छेदक संबंधः नास्ति। अतः फलतावच्छेदक संबंधाभावात् माळवक पदस्य कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण न प्राप्ता। किन्तु अत्र अपादान संज्ञायाः प्राप्तिः। अपादान संज्ञा यद्यपि भवति यद् विश्लेष हेतुभूत क्रियानाश्रयत्वे सति विश्लेषाश्रयत्वस्य माळवक शब्दः कथं विश्लेषाश्रयत्वं विद्यते इति जिज्ञासायाम् अत्र हि बुद्धि परिकल्पितः एव विश्लेषः विद्यते। बुद्धि परिकल्पितस्य विश्लेषस्य माळवक पदार्थे माळवके सत्वात् अत्र पादान संज्ञायाः प्राप्तिः। तस्याः अपादान संज्ञायाः यदा विवक्षा न क्रियते किन्तु कर्मत्वेन विवक्षा क्रियते तदा अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा जायते। एवमेव वृक्षम अवचिनोति फलानि इत्यत्र आदानपूर्व अवचिनोति वृक्षम अवचिनोति फलानि इत्यत्र विभागपूर्वक आदानानुकूलो व्यापारः चिय धातोः अर्थः। तो यदा विभागपूर्वक आदानानुकूलो व्यापारः चिय धातोः अर्थः स्वीक्रियते तदा वृक्षम अवचिनोति फलानि, तो फलानि इत्यत्र फलपदं विभागाश्रयः। विभागाश्रयत्वेन फलतावच्छेदक संबंधेन विभागस्य आश्रयः। यतो हि विभागस्य आश्रयस्यैव अपादान संज्ञा भवति। किन्तु धातुजन्यः धातुव्यापारजन्यः यः विभागः सः विभागः यदि समवाय संबंधेन यत्र तिष्ठति तद्विभागाश्रयस्य भवति कर्म संज्ञा। अथ च तस्यैव विभागस्य आश्रयः यः यत्र विभागस्य आश्रयः यः अवधित्व संबंधेन भवति तस्य भवति च अपादान संज्ञा। अतः विभागस्य अवधित्व संबंधेन आश्रयः वर्तते वृक्षः, अथ च समवाय संबंधेन आश्रयः विद्यते फल इति। अतः फलस्य कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण कर्म संज्ञा, अथ च अवधित्व संबंधेन विभागाश्रयस्य वृक्षस्य अपादान संज्ञा प्राप्ता। तस्याः संज्ञायाः यदा विवक्षा न क्रियते कर्मत्वेन च विवक्षा क्रियते तदा अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा भवति वृक्षम अवचिनोति फलानि इत्येति। एवमेव माणवकं धर्मं ब्रूते। ब्रूते इत्यस्य को अर्थः कंठ ताल्वादि अभिघात जनक
कंठ ताल्वादि अभिघात जन्य ज्ञान जनक शब्द प्रयोग। तो कंठ ताल्वादि अभिघात जनक कंठ ताल्वादि अभिघात जन्य यह ज्ञान जनक शब्द प्रयोग। तो ज्ञान जनक शब्द प्रयोग एव ब्रू धातो अर्थः। तत्र ज्ञानम विषयता संबंधेन धर्मिणि विद्यते धर्मे विद्यते अथ च तदेव ज्ञानम समवाय संबंधेन माळवके विद्यते। यतो हि माळवके एव धर्म विषयिणी जिज्ञासा उपपादनीया विद्यते। अतः अत्र धर्मपदस्य कर्म संज्ञा तु कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण भविष्यति न काचित् विप्रतिपत्तिः। किन्तु माळवक पदस्य यतः माळवकम् उद्दिश्य धर्मस्य उपदेशः क्रियते अतः उद्देश्यत्वात् माळवक पदस्य संप्रदान संज्ञा प्राप्ता। तस्याः संप्रदान संज्ञायाः यदा विवक्षा न क्रियते तदा अकथितं च इत्यनेन सूत्रेण कर्मत्वेन च विवक्षा क्रियते तदा अकथितं च इत्यनेन सूत्रेण माळवकस्य कर्म संज्ञा। एवमेव शास्ति इत्यत्र अर्थः प्रवृत्ति पर्यवसायी शास्तेः अर्थः। तो प्रवृत्ति पर्यवसायी इत्यस्य किं तात्पर्यं यद् धर्मस्य उपदेशस्तु कृतः किन्तु यदि तस्य प्रवृत्तिः न भवति चेत् तदा तस्य उपदेशस्य न किञ्चित् फलम्। अतः यदुद्दिश्य यं माळवकम् उद्दिश्य च उपदेशः क्रियते तस्य माळवकस्य प्रवृत्तिः धर्मे स्यात्। तस्य या लोकव्यवहारः यच्च आचरणं या च क्रिया तया क्रियया अस्य ज्ञानं भवितव्यं। यद् अस्य एतत् कृते यः धर्मस्य उपदेशः जातः तत्स धर्मस्य उपदेशस्य किञ्चित् फलं जातम्। अतः यतः माळवकम् उद्दिश्यैव धर्मं शास्ति अतः माळवकस्य तत्पक्षेपि संप्रदान संज्ञा प्राप्ता। तस्याः संप्रदान संज्ञायाः अविवक्षायां कर्मत्वेन च विवक्षायाम् अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा। एवमेव सतं जयति देवदत्तं यज्ञदत्तः देवदत्तं सतं जयति। जी धातोः अर्थः उत्कर्षानुकूलो व्यापारः। जयति इत्यस्य अर्थः उत्कर्षानुकूलो व्यापारः जी जय इति। किन्तु बलात् पूर्वक उत्कर्षानुकूलो व्यापारः यदा अर्थः विद्यते तदा अत्र सतं जयति देवदत्तम् इत्यत्र देवदत्तस्य अपादान संज्ञा प्राप्ता भवति। अथ च तां संज्ञां प्रबाध्य अथवा कर्म अपादान संज्ञायाः यदा विवक्षा न क्रियते किन्तु कर्मत्वेन विवक्षा क्रियते तदा अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा भवति। एवमेव सुधां क्षीरनिधिं मथनाति इत्यत्र सुधायै प्राप्तये या सुधा प्राप्तये क्षीरनिधिं मथनाति। तो मथनाति इत्यस्य का अंतः स्थित सारभूत द्रव्य प्राप्तये मंथनानो विलोडनानुकूलो व्यापारः। तो विलोडनं रूपं यत् फलं तद् फलं विद्यते क्षीरनिधौ। अतः क्षीरनिधेः कर्म संज्ञा तु भविष्यति कर्तुरीप्सितमम् इति सूत्रेण। यतः अमृत प्राप्तये एव सुधाम् उद्दिश्यैव क्षीरनिधेः मंथनं जायते। अतः उद्देश्यत्वात् सुधा शब्दात् तत्र अपादान संज्ञा कर्म संप्रदान संज्ञा प्राप्ता। तस्याः संज्ञायाः अविवक्षणात् अत्र कर्मत्वेन च विवक्षणात् अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा भवति। सुधां क्षीरनिधिं मथनाति। एवमेव देवदत्तं सतं मुष्णाति ग्रामम् अजां नयति हरति करसति वहति वा। नयतेः संयोगानुकूलो व्यापारः। स्कंधादि ग्रहण पूर्वक उत्तर देश संयोगानुकूलो व्यापारः वहेः अर्थः। बलाद ग्रहण पूर्वक देशांतर प्रापणम हरतेः अर्थः। सर्वत्र
यावन्तः अपि धातवः विद्यन्ते अत्र तत्र सर्वत्र कर्तुरीप्सिततमम् इत्यनेन सूत्रेण एकस्य कर्मसंज्ञा प्राप्ता, अन्यस्य च कदाचित् संप्रदान संज्ञा प्राप्ता भवति, कदाचित् अपादान संज्ञा प्राप्ता भवति, कदाचित् अधिकरण संज्ञा प्राप्ता भवति। तदा अधिकरण संज्ञायाः यदुद्देश्यम् अथ च सप्तम्याः यदुद्देश्यम् पंचम्याः यदुद्देश्यम् अपादानं, तदा तत्तद् संज्ञायाः यद् निमित्तं विद्यते तस्य अविवक्षा दशायाम अथ च कर्मत्वेन विवक्षा दशायाम अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा भवति। इमानि एव उदाहरणानि अस्य सूत्रस्य। अत्र अकथितं च इत्यस्मिन् सूत्रे या कारिका पठिता तस्यां कारिकायां 16 धातवः सन्ति। तत्र एकः विचारः विद्यते यद् 16 धातवः सन्ति, किं तेषां धातूनां समभिव्याहारे एव अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा, अथवा अन्यः अपि कश्चन उपायः, अन्यः अपि कश्चन पन्थाः विद्यते येन अन्येषां धातूनामपि योगे अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा भवति न वा। तत्र यदि समरूपं शब्दस्य शब्द संज्ञा इति सूत्रमादाय कारिकायां पठिताः ये धातवः सन्ति, ते धातवः यदि आनपूर्वी बोधकाः एव भविष्यन्ति चेत् तदा तु तेषां परिगणित धातूनां समभिव्यहारे एव कर्म संज्ञा भविष्यति। किन्तु कारिकायां दुह्याज पच दण्ड रुधि इत्यादि कारिकायां ये धातवः सन्ति ते धातवः न स्वरूपबोधकत्वेन पठिताः किन्तु अर्थबोधकत्वेन पठिताः। अतः ये 16 धातवः सन्ति तेषां धातूनां यः अर्थः निर्धारितः तद अर्थ समानार्थकः अन्यः अपि यदि कश्चन धातुः विद्यते तदा तेषां धातूनां समभिव्याहारेपि अकथितं च इत्यनेन सूत्रेण कर्म संज्ञा भवति इति बोधयितुम् आह अर्थनिबन्धनेयं संज्ञा। इयं संज्ञा इयं कर्म संज्ञा। अकथितं च इत्यनेन सूत्रेण जायमाना या कर्म संज्ञा सा कर्म संज्ञा स्वरूपाश्रिता नास्ति। अर्थात कारिकायां ये धातवः पठिताः सन्ति तद् धातु निमित्तिका एव कर्म संज्ञा नास्ति, किन्तु तेषां धातूनां यः अर्थः विद्यते तदर्थकाः अन्येपि यदि धातवः सन्ति तेषां धातूनां समभिव्याहारेपि कर्म संज्ञा भवति। इदमेव तात्पर्यं विद्यते अर्थनिबन्धनेयं संज्ञा। अत्र च भाष्यम् अत्र च प्रमाणं तदराज सूत्रस्य भाष्यमेव यद् अनेन सूत्रेण विधीयमाना कर्म संज्ञा अर्थनिबन्धना विद्यते। अतएव अर्थनिबन्धना इयं संज्ञा इति मत्वैव उदाहरणं दीयते विवरण रूपेण यद् बलिं भिक्षते वसुधाम्। दुह्याच इति कारिकायां याच धातोरेव पाठः विद्यते, भिक्ष धातोः पाठः नास्ति, किन्तु याच धातोः यः अर्थः तत् समानार्थकः एव भिक्ष धातुः। अतः यथा याच धातु समभिव्याहारे बलिं याचते वसुधाम् इत्यत्र वलेः कर्म संज्ञा, तथैव बलिं भिक्षते वसुधाम् इत्यत्र वलेः अत्र कर्म संज्ञा। यद्यपि मुख्यतः यदि विचारः क्रियते तदा भवन्तः पश्यन्ति यद् धातु पाठे भिक्ष धातोः यः अर्थः निर्धारितः अथ च याच धातोः यः अर्थः निर्धारितः उभयोः समानार्थकत्वं नास्ति। यतोहि भिक्ष धातोः भिक्ष भिक्षायां लाभे अलाभे च याच धातोः याञ्चायां विद्यते। तो भिक्ष धातोः लाभे अलाभे च अर्थात लाभ यदि प्राप्तिः भवति तदापि भिक्षते इति प्रयोगः, न प्राप्तिः भवति चेत् अलाभः भवति तदापि भिक्षते इत्यस्य प्रयोगः, किन्तु याञ्चायाम् अलाभे एव लाभेन इति भवति। अतः उभयोः धात्वर्थयोः मध्ये अस्ति भेदः। यद्यपि समानार्थकत्वं नास्ति तथापि दीक्षितेन उभयोः
धात्वयो उभयोः धात्वर्थयोः समानार्थकत्वं मत्वैव उदाहरणं दत्तं बलिं वीक्षते वसुधाम् एवमेव ब्रू धातोः अर्थः कथनम् एवमेव भास धातुः अर्थः कथनम्। तो ब्रुव धातु समानार्थकत्वं विद्यते भास धातुः। अतः ब्रुव धातु समभिव्यहारे यथा कर्म संज्ञा कथितं इत्यनेन सूत्रेण तथा भास धातु समभिव्यहारेपि अकथितं इत्यनेन सूत्रेण कर्म संज्ञा भवत्येव। माणवकं धर्मं भासते अभिधत्ते भक्ति इति। अस्मिन् सूत्रे अकथितं इति सूत्रे कारकाधिकारः विद्यते। कारकाधिकारस्य किं फलं? यद् कारकं सत् कर्म संज्ञा स्यात्। केनापि सूत्रेण कारक विभक्ति विधायकाः या कारक विभक्तीनाम् अर्थ निर्णायकाः यानि अपि सूत्राणि सन्ति तानि सर्वाणि सूत्राणि कारकम् उद्दिश्यैव करणादि संज्ञानां विधानं क्रियते। तच्च करणादिकं करणत्वादिकम् उद्दिश्य तत्तद् सूत्रेण द्वितीया तृतीया पंचमीनां विधानं भवति। तो तत्र यदि अकथितं च इदमपि सूत्रं यस्य प्रातिपदिकस्य कर्म संज्ञा विधीयते तस्य प्रातिपदिकस्य पूर्वं कारक संज्ञा अपेक्षिता भवति। कारकम् उद्दिश्यैव कर्म संज्ञायाः विधानं क्रियते अनेन सूत्रेण। अतः ग्रंथकारः फलं पृच्छति यद् अस्मिन् सूत्रे कारकाधिकारस्य किं फलं। तत् फलं वक्तुम् आह ग्रंथकारः यत् कारकं किं माळवकस्य पितरं पन्थानं पृच्छति। माळवकस्य पितरं पन्थानं पृच्छति इत्यस्मिन् वाक्ये माळवकपदात् माळवकपदस्य कर्म संज्ञा न भवति। यतोहि माळवकस्य पितरं पन्थानं पृच्छति। माळवकपदार्थस्य पितृपदार्थेन सह अन्वयः। अतः क्रियायाम् अन्वयाभावात् माळवकपदस्य कारक संज्ञा न जायते। माळवके कारकत्वं नोपपद्यते, कारकत्वं नैव उपजायते। अतः कारकत्वाभावादत्र अकथितं चैतन्येन सूत्रेण कर्म संज्ञा न भवति। अतः माळवकस्य पितरं पन्थानं पृच्छति इति। इदानीम् एकं विशिष्टं वार्तिकम् आगतम् अकर्मक धातुभिर्योगे देशः कालो भावो गंतव्यो अध्वा च कर्म संज्ञा इति वाच्यम्। कर्म संज्ञकः इति वाच्यम्। अनेन वार्तिकेन कर्म संज्ञा विधीयते। किं विचारयन्तु। इतः पूर्वं कर्म संज्ञा विधायकं यद् सूत्रं त्रयं कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् अथ च अकथितं च किम एभिः सूत्रैः कर्म संज्ञा न संभवति। येषु स्थलेषु अनेन वार्तिकेन कर्म संज्ञा क्रियते। अनेन वार्तिकेन येषु स्थलेषु कर्म संज्ञा विधीयते। किं तेषु स्थलेषु पूर्वं यत् सूत्रं प्रतिपादितं यत् सूत्रम् उक्तं तैः सूत्रैः किं कर्म संज्ञा न भवितुमर्हति। अतः अस्मिन् वार्तिक विचार प्रसंगे अस्ति कानिचित् मतानि सन्ति। अस्ति कश्चन विषयः यस्य विषयस्य उपस्थापनम् आवश्यकम्। तत्र वार्तिक विचार प्रसंगे मुख्यतया पूर्वम् अस्य वार्तिकस्य उत्थाने किं बीजम्, अस्य वार्तिकस्य उत्थाने किं बीजम् इत्यस्मिन् पक्षे विचारणीयः। अथ च अस्मिन् वार्तिके अकर्मक शब्दः आगतः। अकर्मक शब्द सकर्मकपेक्षया भवति। अतः किं नाम सकर्मकत्वम् अकर्मकत्वं च किं। व्याकरणे एषां धातूनां कृते सकर्मकत्वव्यवहारः भवति, एषां च धातूनां कृते अकर्मकत्वव्यवहारः भवति। तयोः सकर्मकत्वाकर्मकत्वयोः व्यवहारे निर्णये च बीजं किमिति द्वितीयः पक्षः, द्वितीयः विषयः यस्य उपस्थापनं कर्तव्यं भविष्यति। एवमेव केचन आचार्याः
अस्य वार्तिकस्य प्रत्याख्यानं कृतम्, अस्य वार्तिकस्य नैरर्थक्यं प्रतिपादितं, तस्य नैरर्थक्यस्य बीजं किमस्ति, तच्च बीजं समीचीनमस्ति न वा इत्यस्मिन् विषयेऽपि विचारः उपस्थापनीयः वर्तते। अयमपि विवेच्य विषयः। अतः इति पक्षत्रये अहं विचारम् उपस्थापयामि एकैकशः पक्षे, एकैके पक्षे। तत्र प्रथमः पक्षः विद्यते यद् वार्तिकस्य उत्थाने बीजं किमस्ति। तत्र भवन्तः विचारयन्तु यद् अस्मिन् अनेन वार्तिकेन अकर्मक इति अस्मिन् वार्तिके अकर्मक इति शब्दः पठितः वर्तते। अस्मिन् वार्तिके अकर्मकः इति शब्दः पठितः। अकर्मक धातुभिर्योगे देशः कालः भावो गन्तव्य, देशः कालः भावः गन्तव्य अध्वा च, अर्थात अध्वनः कर्म संज्ञा विधीयते। देशस्य कर्म संज्ञा देशवाचकस्य शब्दस्य, कालवाचकस्य शब्दस्य, भाव यानी क्रिया अर्थात क्रियावाचकस्य शब्दस्य। तत्र यानि सूत्राणि सन्ति, कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् अथ च अकथितं च, एभिः सूत्रैः प्रायः किं सर्वथा सकर्मक धातु स्थले एव कर्म संज्ञायाः विधानं कृतम्, अकर्म संज्ञायाः स्थले विधानं नैव कृतम्। अतः वार्तिकारेण अस्य वार्तिकस्य उत्थानं कृतं। तत्र विचारणीयं यद् सकर्मक अकर्मक सकर्मकाकर्मकयोः निर्धारणे बीजं किमस्ति, व्याकरणे किमस्ति। यद् भगवता सूत्रकारेण पाणिनिना बहुषु सूत्रेषु सकर्मकत्वम् उद्दिश्य कार्यस्य विधानं कृतम्, अकर्मकत्वं च उद्दिश्य कार्यं विधत्तम्। किन्तु सकर्मक संज्ञा केन सूत्रेण भवति, अकर्मक संज्ञा केन सूत्रेण भवति इति व्याकरणे सकर्मक अकर्मक संज्ञा विधायकं, सकर्मक संज्ञा विधायकं अथ च अकर्मक संज्ञा विधायकं सूत्रं नास्ति। किन्तु सकर्मकत्वम् उद्दिश्य कार्यं विहितम्, अकर्मकत्वं च उद्दिश्य कार्यं विहितं, किन्तु सकर्मक संज्ञा न कृता केनापि सूत्रेण, अकर्मक संज्ञा न कृता केनापि सूत्रेण। तो यदि सकर्मक संज्ञायाः ज्ञानमेव न भविष्यति, अकर्मकस्य च ज्ञानमेव न भविष्यति, तदा कथम अस्माभिः सकर्मकत्वम् उद्दिश्य कार्यं क्रियते, कथं च कर्मकत्वम् उद्दिश्य कार्यं कर्तुं शक्यते। अतः पूर्वं सकर्मकस्य निर्धारणं कथं भवति, अकर्मकस्य निर्धारणं कथं भवति इति ज्ञानम् आवश्यकम्। इदं च ज्ञानं कर्मवत् कर्मणा तुल्यक्रियः इत्यस्मिन् सूत्रे भगवता भाष्यकारेण अयं विषयः प्रतिपादितः यद् कथं व्याकरणे सकर्मकस्य निर्धारणम् अकर्मकस्य च निर्धारणं भवति। केषां धातूनां कृते सकर्मकत्व व्यवहारः, केषां धातूनां च कृते अकर्मकत्व व्यवहारः। तत्र उक्तं यद् कर्मणा इति किम्, तो कर्मणा सूत्र घटक कर्मवत् कर्मणा तुल्यक्रियः इति सूत्र घटक कर्मणा इति विवेचन प्रसंगे उक्तं यद् धातुवाच्ययोः एकनिष्ठतायां भवति अकर्मकः। अर्थात इयं पंक्तिः भाष्यस्य नास्ति, किन्तु भाष्य पंक्तेः तात्पर्यमेव इदं विद्यते। भाष्य पंक्तिः तु इत्थं विद्यते, कथं को सकर्मकः, तो भिन्नाधिकरणत्वात् अथ च अकर्मकः समानाधिकरणत्वात् इति। तत्र भिन्नाधिकरणत्वात् अर्थात् भिन्नाधिकरणत्वेन सकर्मकत्वं भवति इत्यस्य किं तात्पर्यं, यद् धातुवाच्ययोः फलव्यापारयोः मध्ये यत्र फलाधिकरणं
भिन्नं भवति अथ च व्यापाराधिकरणं व्यापारतावच्छेदक संबंधेन व्यापारस्य अधिकरणं भिन्नं अथ च व्यापारस्य यद् अधिकरणं ते तस्य तदधिकरणापेक्षया फलस्य अधिकरणं भिन्नं भवति यत्र सः धातुः सकर्मकः। एवमेव एकाधिकरणत्वात् अर्थात धातुवाच्ययोः फलव्यापारयोः यत्र एकाधिकरणत्वं विद्यते सः धातुः भवति अकर्मकः। इमम् एव उद्दिश्यम् इमम् एव तात्पर्यम् आदाय इदमेव तात्पर्यम् आदाय भूषणकारेण उक्तं फलव्यापारयोः एकनिष्ठतायाम् अकर्मकः धातुस्तयोः धर्मिभेदे सकर्मक इति उदाहृतः। फलव्यापारयोः एकनिष्ठतायाम् अकर्मकः अर्थात धातोः वाच्यः यत् फलं व्यापारश्च तयोः एकनिष्ठतायाम् एकाधिकरणवृत्तित्वात् अकर्मकः भवति। अथ च भिन्नाधिकरणत्वात् एकनिष्ठतायाम् अकर्मकः धातुस्तयोः धर्मिभेदे सकर्मक इति उदाहृतं या सकर्मकत्वम् उदाहृतम्। अनया रीत्या फल धातोः धातुपद वाच्य माने धातुपदानां धातुपदवत्वेन संकेतितानां सकर्मकत्व अकर्मकत्वस्य च निर्धारणं भवति। किन्तु इयं रीतिः सकर्मकत्व अकर्मकत्वस्य निर्धारणे स्वीकार्ये सति यदि इयमेव रीतिः स्वीक्रियते सकर्मकत्व निर्धारणस्य अथ च अकर्मकत्व निर्धारणस्य इयं सरणिः यदि सकर्मकत्वस्य निर्णायिका अथ च अकर्मकत्वस्य निर्णायिका भविष्यति चेत् तदा मम दृष्ट्या किंचित समीचीनं न प्रतिभाति। यतोहि स्वयमेव सूत्रकारेण तदर्हति इत्यनेन द्वितीयान्त समर्थेभ्यः अर्हति इत्यर्थे ठग प्रत्ययः भवति इत्यर्थकं तदर्हति इति सूत्रम् उक्तम्। एवमेव परिपन्थं च तिष्ठति इदं सूत्रं भगवता सूत्रकारेण उक्तं। परिपन्थं च तिष्ठति अस्यापि सूत्रस्य अयमेव अर्थः यद द्वितीयान्त समर्थेभ्यः तिष्ठति इत्यर्थे परिपन्थ शब्दात् ठक् प्रत्ययः। एवमेव तृतीयं सूत्रमस्ति तत् प्रत्यय अनुपूर्वम् ईप्लोमानुकूलम् तत्पदेन तत्र द्वितीयान्तस्य अनुकरणं भवति अथवा द्वितीयान्तस्य परामर्शः भवति। अतः तेनापि सूत्रेण तत् प्रति अनुपूर्वम् ईप्लोमानुकूलम् अनेन सूत्रेणापि द्वितीयान्त समर्थेभ्यः वर्तते इत्यर्थे अवपूर्वक प्रतिपूर्वक अथ च अनुपूर्वक ईप्लोम अनुकूल शब्देभ्यः ठक् प्रत्ययः विधीयते यथा प्रतीपं वर्तते प्रातीपिकम्। भवन्तः विचारयन्तु यत् यदि फलव्यापारयोः एकनिष्ठतायाम् अकर्मकः तदा वृत्तधातोः यः फलं वृत्तधातोः यत् फलं यश्च व्यापारः उभयोः एकनिष्ठत्वेन अकर्मकत्वं व्यवह्रियते। अकर्मक धातु सत्वे कथं द्वितीयान्तं पदं लभ्यते। अकर्मक धातु समभिव्यहारे कथं द्वितीयान्तं पदं लभ्यते। द्वितीयान्त पदस्य अलाभात् द्वितीयान्त समर्थेभ्यः वर्तते इत्यर्थे ठक् प्रत्ययः भवति। अर्हति इत्यर्थे ठक् प्रत्ययः भवति इति यत् तत्तद् सूत्रेण तत्तद् अकर्मकत्वेन
गृहीतः यः धातुः तं धातुम् उद्दिश्य यत् यत् कार्यस्य विधानं कृतं तद कार्य विधानस्य वैयर्थ्यापत्तिः। अतः अन्या काचित् सरणिः आश्रयणीया वर्तते यत् सकर्मकत्व निर्धारणस्य अकर्मकत्व निर्धारणस्य च। तो तत् सा च सरणिः का भवितुमर्हति इति जिज्ञासायाम् उच्यते। अतः जिज्ञासायाम् उच्यते एतत् कृते पूर्वं कर्तुरीप्सिततमं कर्म इति सूत्रस्य सूत्रार्थ विषये अवश्यमेव किंचित ध्यानं दातव्यं वर्तते। कथं यत् अत्र सूत्रे कर्तुः ईप्सिततमं कर्म इति तु संज्ञापरं विद्यते एव। ईप्सिततमं ईप्सित इत्यत्र आप धातोः सन प्रत्ययः जातः। ईप्स इत्यनन्तरम् अक्ता प्रत्ययः जातः। अक्ता प्रत्ययः विहितः ईप्सितः इति भवति, ईप्सितम् इति भवति अथवा पुल्लिङ्गे ईप्सितः इति। तत्र आप धातोः अर्थः कः अस्ति? सम्बन्धः, व्याप्तिः अर्थः। व्याप्तिः व्याप्ति अनुकूलो व्यापारः। यतोहि वैयाकरणानां मते फलव्यापारयोः धातुः फलव्यापारौ धात्वर्थः, अतः व्याप्ति अनुकूलो व्यापारः। तत्र व्याप्तिः फलकोटौ प्रविष्टः, व्याप्तिश्च तत्र सम्बन्धः। स च सम्बन्धः कः? तो कर्तृपदार्थ विशेषणीभूत व्यापारद्वारकः। अतः व्यापारद्वारकः यः सम्बन्धः सः द्विविधः भवति, जन्यरूपः जन्नताश्रयरूपः। अतः कर्तृवृत्ति व्यापारजन्यं यद् भवति तस्य कर्म संज्ञा अथ च व्यापारजन्याश्रयस्य कर्म संज्ञा। व्यापारजन्याश्रयस्य कर्म संज्ञायाः उदाहरणं तु स्पष्टमेव। देवदत्तः ओदनं पचति। कर्तृवृत्ति व्यापारः विक्लित्य अनुकूलो व्यापारः। व्यापारजन्यं फलं विक्लितिरूपं, तद् विक्लितिरूपस्य फलस्य आश्रयः ओदनीति। अतः ओदनस्य कर्म संज्ञा। किन्तु यदा यः द्विविधः सम्बन्धः उक्तः, यद् कर्तृवृत्ति व्यापारजन्यस्य कर्म संज्ञा अथ च कर्तृवृत्ति व्यापारजन्याश्रयस्य च कर्म संज्ञा, तो जन्याश्रयस्य कर्म संज्ञा तो स्पष्टा एव जन्यस्य कर्म संज्ञा। तो व्यापारजन्यं किं भवति? तो व्यापारजन्यं फलं भवति। अतः कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण यथा कर्तृवृत्ति व्यापारजन्याश्रयस्य कर्म संज्ञा विधीयते तथा कर्तृवृत्ति व्यापारजन्यस्य फलस्यापि कर्म संज्ञा विधीयते। यदा फलस्यापि कर्म संज्ञा विधीयते तदा फलेपि कर्मत्वात् द्वितीय भवितुमर्हति। किन्तु फलस्य अप्रातिपदिकत्वात् धातुको क्षिप्रविष्टत्वात् तत्र द्वितीया तु न भवितुमर्हति, द्वितीयायाः अयोग्यत्वात्। किन्तु तस्याः संज्ञायाः फलस्यापि व्यापारजन्य फलस्य कर्म संज्ञायाः विधाने किं फलं किं तात्पर्यं? तो तत्र इदमेव तात्पर्यं यद् यदा कर्तुरीप्सिततमम् इत्यनेन सूत्रेण व्यापारजन्यस्य फलस्य कर्म संज्ञा विधीयते तदा तस्मिन् फले अभेदेन यस्य अन्वयः भवति तस्यापि कर्म संज्ञा तेन पदेनापि द्वितीया भवति, यथा स्तोकं पचति इत्यत्र। स्तोकं पचति इत्यत्र हि कर्तुः इत्यनेन सूत्रेण यतः व्यापारजन्यस्य फलस्य कर्म संज्ञा कृता तस्मिन् फले अभेदेन अन्वितः वर्तते स्तोकः। अतः स्तोक शब्दस्यापि कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेणैव जातम्। एवं रीत्या किम् इदं वक्तुं शक्यते यत् यस्य धातोः यत् फलं तस्य फलस्य यदि कर्म संज्ञा भवति तदा सः धातुः सकर्मकः। यस्य धातोः
फलस्य कर्म संज्ञा न भवितुमर्हति तस्य तस्य सह धातुः अकर्मकः इति। यथा पच धातोः तु विक्लिति रूपस्य फलस्य यदा कर्म संज्ञा क्रियते तदा तस्मिन् कर्मणि अभेदेन अन्वितः यः पदार्थः स्तोकादि पदार्थः शोभनादि पदार्थः तयोः स्तोक शोभनादि पदयोः कर्म संज्ञा भवति। किन्तु देवदत्तः वर्तते इत्यत्र वृत्त धातु जन्यं यत् फलं वर्तनानुकूलो व्यापारः तत्र वर्तन रूपस्य फलस्य क्रियतां कर्म संज्ञा किन्तु तस्याः कर्म संज्ञायाः न किमपि फलम्। एवञ्च एवं भूतः यः धातुः विद्यते यद् यस्य धातोः फलस्य न कर्म संज्ञा भवति सह धातुः अकर्मकः। यस्य धातोः फलस्य कर्म संज्ञा भवति तस्याः कर्म संज्ञायाः अस्ति किंचित् फलं सह धातुः सकर्मकः इति। किम् इदं कारणमस्ति सकर्मकस्य सकर्मकत्वस्य अकर्मकत्वस्य च निर्धारणस्य। किन्तु इदं प्रतिभाति एवमेव प्रतिभाति किन्तु एवं अर्थे स्वीकारे कि यस्य धातोः व्यापार माने यस्य धातोः यत् फलं तस्य फलस्य यदि कर्म संज्ञा भवति तस्याः कर्म संज्ञायाः यदि किंचित् फलं स धातुः एव सकर्मकः तदा कथं प्रातीपिकम् इत्यत्र प्रतीपं वर्तते प्रातीपिकम् इत्यत्र वृत्त धातु जन्यं यत् फलं वृत्तवर्तने तस्य फलस्य न कर्म संज्ञा अतः तस्मिन् फले अन्वितस्य प्रतीप पदार्थस्य प्रतीप पदस्य कर्म संज्ञा न भविष्यति। कर्म संज्ञायाः अभावे द्वितीयान्तत्वं न संभवति। द्वितीयान्तत्वाभावे कथम अत्र ठक प्रत्ययः द्वितीयान्त समर्थेभ्यः द्वितीयान्त समर्थेभ्यः वर्तते इत्यर्थे ठक प्रत्ययः कथम। अस्य उत्पत्तिः ठक प्रत्ययस्य उत्पत्तिः द्विधा भवितुमर्हति। तत्र एकः पन्थः विद्यते यद् ज्ञापकात् यतोहि अत्र कर्म संज्ञा न कथमपि भवितुमर्हति अतः ज्ञापकात् अत्र द्वितीया। अथवा क्रिया विशेषणानां कर्मत्वमित्यनुशासनेन अत्र कर्मत्वम् अतिदिश्यते अतः कर्मत्वाच्च द्वितीया। तो यतोहि प्रतीपं वर्तते इत्यत्रापि प्रतीप पदार्थस्य क्रियायामेव विशेषणम्। किन्तु क्रिया विशेषणानां कर्मत्वम् इत्यस्मिन् अनुशासने क्रियापदेन किं ग्राह्यम् अयमपि एकः विचारः। तो प्रतीपं वर्तते इत्यत्र यदि इत्यत्र क्रिया विशेषणानां कर्मत्वमित्यनुशासनेन यदि कर्मत्वम् अतिदिश्यते तो तत्र पूर्वं क्रियायाः निर्धारणं कर्तव्यम्। यदि क्रियापदेन किं गृह्यते तत्र क्रियापदेन किं गृह्यते इति निर्धारण प्रसंगे कर्मणा यमभिप्रैति ससंप्रदानम् इति भाष्यम् इदानीं स्मरामि। तत्र कर्मणा यमभिप्रैति ससंप्रदानम् इत्यस्मिन् भाष्ये भगवता भाष्यकारेण क्रियाया यमभिप्रैति ससंप्रदानम् इति वार्तिकस्य खण्डनाय उक्तं यद् क्रियापि क्रियया ईप्सितं भवति। क्रियापि क्रियया ईप्सितं भवति कथं। तो संदर्शन अथ च प्रार्थना इत्यादि व्यवसाय जन्या या क्रिया तया क्रियया शयन क्रिया ईप्स्यते। अतः शयन रूपं फलं जातं व्यवसायात् प्रार्थना अथ च प्रार्थनाजन्या या क्रिया प्रार्थनात्मिका या क्रिया तया क्रियया जन्यं यत् फलं तद क्रियाजन्यं यत् फलं शयन रूपं फलं तस्मिन् शयन रूपे फले तस्मिन् तद शयन रूप फल
कर्मणा तदसयन रूप फलोद्देश्यकं विद्यते विद्यते पति इति अतः पतिपदस्य कर्म संप्रदान संज्ञा भविष्यत्येव अस्य वार्तिकस्य न काचित् उपयोगिता। तो वार्तिक प्रत्याख्यानाय भगवता भाष्यकारेण उक्तं क्रियापि क्रियया ईप्सितं भवति। तो क्रियापि क्रियया ईप्सितं भवति इति भाष्योक्त सिद्धांतम आदाय वृत्तिकृता काशिका वृत्तिकारेण प्रतीपं वर्तते प्रातीपिकम् इत्यत्र क्रिया विशेषणानां कर्मत्वम् इति सिद्धान्तमादाय द्वितीयायाः तत्र उपपत्तिः कृता। तो द्वितीयायाः यदा उपपत्तिः जाता तदा ठक् प्रत्यये न काचित् विप्रतिपत्तिः। तत्र क्रियायापि क्रियया ईप्सिता भवति इत्यनेन क्रियापि क्रियया ईप्स्यते या क्रियापि ईप्सिता भवति क्रियया यदा स्वीक्रियते तदा क्रियाविशेषणानाम् इत्यस्य उपपत्तिः कथं भवति। तो अस्य वचनस्य उपपत्तिः अनया रीत्यैव भवति यद् तत्र क्रियापदेन भेदः न वर्तते। अर्थात क्रियापदेन फलं गृह्यते व्यापारो वा गृह्यते इति भेदः न वर्तते। अतः क्रियामात्रस्य धात्वर्थमात्रस्य क्रियापदेन गृह्यते। यदा धात्वर्थमात्रं क्रियापदेन गृह्यते तदा व्यापारान्वयी यः भवति तत्रापि कर्मसंज्ञा अथ च फलान्वयी यः भवति तस्यापि कर्मसंज्ञा। यथा कुटिलं गच्छति मंदं गच्छति मंदं गच्छति इत्यत्र कुटिलं गच्छति इत्यत्र कुटिल पदार्थस्य गतौ एव अन्वयः व्यापारे एव अन्वयः। तो हि कौटिल्यं गतौ एव विवक्ष्यते। तत्र कौटिल्यं यदा गतौ एव विवक्ष्यते तदा क्रियाविशेषणानां कर्मत्वम् इति अनुशासने नैव तत्र कर्मत्वं भवितुमर्हति। यतो हि व्यापाराश्रयस्य कर्तृसंज्ञा एव भवति व्याकरणे। अतः तत्र क्रियाविशेषणानां कर्मत्वम् इत्यनुशासनेन तत्र द्वितीया कर्तव्या भवति। तो यदा क्रियाविशेषणानां कर्मत्वम् इत्यनुशासनं स्वीकृतं तदा प्रातीपं वर्तते प्रातीपिकम् इत्यत्रापि प्रतीप पदार्थस्य क्रियान्वयी जातः। यदा च क्रियान्वयी जातः तदा अनेन अनुशासनेन कर्मत्वं भविष्यति। अतः तत्तद् सूत्रेण द्वितीयान्त समर्थेभ्यः ये प्रत्ययाः विधीयन्ते तेषां प्रत्ययानाम् उत्पत्तिः जायते न काचित् विप्रतिपत्तिः। एवं रीत्या यदि क्रियाविशेषणानां कर्मत्वं भवति चेत् तदा अत्रापि अनेन वार्तिकेन येषु स्थलेषु कर्मसंज्ञा विधीयते तेषु स्थलेषु अपि क्रियाविशेषणानां कर्मत्वम् इत्यनेनैव भवितुमर्हति। यद्यपि इदं वार्तिकं न सम्यक् प्रतिभाति किन्तु क्रियाविशेषणानां कर्मत्वम् इति सिद्धान्ते तु क्रियापदेन फलस्यैव ग्रहणं भवति। यदा च क्रियापदेन फलस्यैव ग्रहणं क्रियते तदा अनेन अनुशासनेन अत्र द्वितीया न भवितुमर्हति। अतः इदम् अनुशासनम् आवश्यकम्। क्रियाविशेषणानां कर्मत्वम् इति अनुशासनाभावे प्रतीपं वर्तते प्रातीपिकम् इत्यत्र तत् प्रत्यनुपूर्वम् ईप लोमानुकूलम् अनेन सूत्रेण कथं ठक् प्रत्ययस्य विधानं तदा ज्ञापकातेव स्वीकरणीयम्। एवमेव परिपन्थं च तिष्ठति। अनेनापि सूत्रेण ज्ञापकादेव तत्र क्रियाविशेष तत्र अकर्मकस्थले द्वितीयायाः उपपत्तिः कार्या कर्मसंज्ञायाः विधानं कर्तव्यम्। अनया रीत्या अस्य वार्तिकस्य उत्थानं भवति।
अत्र अकर्मक पदम आगतम। अकर्मक इत्यत्र न विद्यते कर्म एषान्ते अकर्मकाः इति व्युत्पत्तिः कृता वर्तते। तो किम अत्र त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता का भाव विवक्षितः। अकर्मक अकर्मक इत्यत्र नास्ति न विद्यते कर्म एषान्ते अकर्मकाः। तो नयर्थः यह अभावः अत्र किम त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता का भाव। यदि त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता का भाव विद्यते तदा बदतो व्याघातः भविष्यति। यत् कर्म संज्ञापि क्रियते अथ च अकर्मकत्वमपि उच्यते। अतः अत्र कर्म पदेन त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता अभावः न स्वीकर्तव्यः। कर्म पदेन त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता का भावः न स्वीकर्तव्यम्। किन्तु यद्धातु समभिव्यहारे कर्मत्वं यद्धातु समभिव्यहारे कर्मत्वं न उद्भूतं किन्तु अंतर्भूतं विद्यते। कर्मत्वं अंतर्भूतं विद्यते। सह एव यद्धातु समभिव्यहारे कर्मत्वं न उद्भूतं। अकर्मक पदेन अस्मिन् वार्तिके अकर्मक पदेन तेषामेव धातूनां ग्रहणं कर्तव्यम्। न तु सर्वथा त्रैकालिक संसर्गावच्छिन्न प्रतियोगिता अभावः कर्मत्वाभावः इति स्वीकर्तव्यम्। एवं रीत्या आस धातु यह आस धातु वर्तते, यह वृत धातु वर्तते, एवमेव यावन्तः अपि अकर्मकत्वेन व्यवहृताः धातवः सन्ति तत्र सर्वत्र किम द्वितीया कर्तव्या भवति। तो सर्वत्र तो द्वितीया न कर्तव्या भवति। अतः वार्तिके परिगणितं यत् देश काल भाव गंतव्य अध्वाचा एतेषाम् एव अकर्मक धातुभिर्योगे कर्म संज्ञा भवितुम् अर्हति। यथा तदर्हति इत्यत्र अर्हति इति परिगणितम्। अर्हति इत्युक्तं परिपन्थञ्च तिष्ठति इत्यत्र तिष्ठति इत्यस्य उपादानं कृतम्। एवमेव यत्र यत्र भगवान् पाणिनिः अकर्मकत्वम् उद्दिश्य कार्यम् इच्छति तत्र तत्र तत्तद्धातोः नाम उच्चारण पूर्वकं सूत्रे तद्धातु निष्पन्नं पदं गृह्णाति। यथा तदर्हति परिपन्थञ्च तिष्ठति इत्यादि स्थले। तद्वद अस्मिन् अपि वार्तिके परिगणनं जातं यद् अकर्मक धातुभिर्योगे अर्थात अकर्मक धातु समभिव्याहारे अथवा अकर्मकत्वेन व्यवहृतः यः धातुः तेन धातुना निष्पन्नं यद् क्रियावाचकं पदं तद् घटितं यद् वाक्यं तस्मिन् वाक्ये 30 दिनात्मकस्य कालस्य बोधकः यः मास शब्दः तस्य मास शब्दस्य अध्व शब्दस्य अध्वन शब्दस्य देशवाचकस्य शब्दस्य अथ च देश क्रियावाचकस्य शब्दस्य च कर्म संज्ञा भवति। यथा उदाहरणं प्रदर्शितं यद् कुरुन् सुपति इति देशवाचकः शब्दः अथ च मासम् आस्ते इत्यत्र मास शब्दः कालवाचकः 30 दिनात्मकः यः कालः सः मासः इति। अर्थात 30 दिनात्मकः यः कालः तत् काल समुदायः एव मासपदेन उच्यते। अतः अत्र मासवाचकं पदम्। एवमेव गोदोहम् इत्यत्र गोदोह शब्दः क्रियावाचकः अथ च क्रोशम् इत्यत्र क्रोश इति शब्दः मार्गवाचकः। अतः देश काल भाव गंतव्य देश काल भाव अथ च गंतव्य और अध्वा एतेषां कर्म संज्ञा अकर्मक धातुभिर्योगे जाता अनेन वार्तिकेन।
इदानीं वार्तिकस्य प्रत्याख्यानं कुर्वन्ति केचन आचार्याः। तैः तैः आचार्यैः रीतिः उक्ता यद् अनया रीत्या वार्तिकस्य प्रत्याख्यानं कर्तव्यं। सा च सरणिः विद्यते, सा च रीतिः विद्यते यद् यावन्तः अपि धातवः सन्ति अकर्मकत्वेन परिगृहीताः तेषु सर्वेषु धातुषु अंतर्भूता एका क्रिया भवति। कोऽपि एवं भूतः अकर्मकत्वेन स्वीकृतः धातुः न विद्यते। एषु धातुषु या यस्मिन् धातौ अंतर्भूता क्रिया न स्यात्। यथा वर्तनं व्रतुः धातुः विद्यते व्रतुवर्तने, तो वर्तनं करोति। वर्तनं करोति इत्यत्र अर्थात् वृतुधात्वर्थे क्रियधात्वर्थः यः व्यापारः सः तस्य व्यापारस्य अंतर्भावः विद्यते। यदा वृतुधात्वर्थे क्रियधात्वर्थ व्यापारस्य अंतर्भावः क्रियते तदा वर्तनं करोति इत्यत्र वर्तनं फल रूपं जातम्। तस्मिन् फल रूपे वर्तने यस् अन्वयः तत्रापि द्वितीया विभक्तिः। अतः वर्तनं फलं तद् फलस्य आश्रयः यः भवति तस्य कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेणैव भवितुमर्हति। एवमेव उक्तं कुरून् स्वपिति। कुरून् स्वपिति इत्यत्र तो स्वापः क्रियते या कुरून् स्वपिति इत्यत्र स्वापः क्रियते। तो स्वापः क्रियते अत्रापि अभिव्याप्ति रूप अर्थात कुरुम अभिव्याप्य स्वपिति। तो अत्रापि अभिव्याप्य रूपा क्रिया विद्यते, अंतर्भूता क्रिया विद्यते अभिव्याप्य रूपा। अभिव्याप्य रूपा च क्रिया सकर्मिक कर्म सहिता विद्यते। अतः अत्रापि कुरुपदस्य कर्म संज्ञा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण भवितुमर्हति। एवंच आहत्य वक्तुं शक्यते यद् यः कश्चन धातुः अकर्मकत्वेन परिगणितः अकर्मकत्वेन व्यवहृतः तस्मिन् धातौ अंतर्भूत क्रियाम् आदाय अंतर्भूत क्रियाम् आदाय अकर्मक धातु स्थलेपि कर्म संज्ञा भवितुमर्हति। अस्य वार्तिकस्य न काचित् उपयोगिता। एतस्मिन् अर्थे प्रमाणमपि दत्तं यद् देश काल भावाध्वानाम् अंतर्भूत क्रियांतरैः देश काल अध्वभावानाम् अंतर्भूत क्रियांतरैः सर्वैः अकर्मकैः योगे कर्मत्वम् उपजायते। तो सर्वैः अकर्मकैर्योगे कर्मत्वम् उपजायते। तो कर्मत्वम् उपजायते केन अनुशासनेन कर्मत्वम् उपजायते। तो कर्तुरीप्सिततमं कर्म इति अनुशासनेनैव कर्मत्वम् उपजायते। कथम अंतर्भूत क्रियांतरैः। तो अंतर्भूत क्रियांतरैः सर्वैः अकर्मकैः योगे। किंतु विचारयन्तु यदि सर्वैः अकर्मकैः योगे अंतर्भूत क्रियांतरम् आदाय कर्म संज्ञा विधीयते तदा सर्वेषाम् अकर्मक धातूनां समभिव्यहारे कर्म संज्ञा भविष्यति। एवं सति कः धातुः सकर्मकः कः धातुः अकर्मकः इति भेदः न कर्तुं शक्यते। इति भेदस्यैव विलयः भविष्यति। यतो भर्तृहरिणा किमुक्तम् अंतर्भूत क्रियांतरैः सर्वैः अकर्मकैः योगे कर्मत्वम् उपजायते। तो यदि सर्वैः अकर्मकैः योगे अंतर्भूत क्रियाम् आदाय अंतर्भूत क्रियांतरे अंतर्भूत क्रियाम् आदाय सर्वेषाम् अकर्मकानां समभिव्यहारे कर्मत्वम् उपजायते कर्मत्वम् अतिदिश्यते चेत
कर्म संज्ञा क्रियते चेत कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण तदा कः धातुः अकर्मकः कश्च धातुः सकर्मकः अपि च यदि अंतर्भूत क्रियांतरैः सर्वैः अकर्मकैर्योगे कर्मत्वं स्वीक्रियते चेत तदा कालाध्वनोरत्यंत संयोगे इति सूत्रस्य वैयर्थ्यापत्तिः अथ च अधिसिंह स्थासां कर्म इति सूत्रस्य वैयर्थ्यापत्तिः यतो हि कालाध्वनोरत्यंत संयोगे इत्यनेनापि सूत्रेण अत्यंत संयोगे निरंतर संयोगे व्यवधानाभावे एव कर्म संज्ञा विधीयते कुत्र कालवाचकस्य शब्दस्य अध्वनः इत्यस्य माने मार्गवाचकस्य शब्दस्य यथा मासम अधीते अधिपूर्वक इंग धातुः अपि अकर्मकत्वेन परिगणितः अकर्मकत्वेन यदा परिगणितः यदि अत्रापि अभिव्याप्ति रूप क्रियाम आदाय अंतर्भूता या अभिव्याप्ति रूपा क्रिया ताम क्रियाम आदाय यदि कर्म संज्ञा क्रियते तदा कर्तुरीप्सिततमं कर्म इत्यनेन सूत्रेण इव कर्म संज्ञा भविष्यति का आवश्यकता अकर्मक धातु का आवश्यकता कालाध्वनोरत्यंत संयोगे इति सूत्रस्य अतः सर्वैः अकर्मकैः योगे अंतर्भूतां क्रियाम आदाय कर्म संज्ञा न कर्तव्या भर्तृहरिणा च उक्तम यद क्रियांतरैः सर्वैः अकर्मकैः योगे अतः सर्वैः अकर्मकैः योगे क्रियांतराम आदाय यदि कर्म संज्ञा विधीयते तदा कालाध्वनोरत्यंत संयोगे इति सूत्रस्य वैयर्थ्यापत्तिः स्पष्टमेव तत्रापि अनया रीत्यैव अंतर्भूत अभिव्याप्ति रूप क्रियाम आदाय अभिव्याप्ति रूपां क्रियाम आदाय एव कर्म संज्ञा भविष्यति नास्ति आवश्यकता कालाध्वनोरत्यंत संयोगे इति सूत्रस्य अतः तत्र किं कर्तव्यं तो यत्र अंतर्भूतां क्रियाम आदाय कर्मत्वं प्रसिद्धं तत्रैव कर्म संज्ञा कर्तव्या यत्र अंतर्भूतां क्रियाम आदाय अपि कर्मत्वं न प्रसिद्धं तत्र कर्म संज्ञा न कर्तव्या भवति अन्यथा यथा कटं करोति इति प्रयोगः भवति तथा कटाय करोति इत्यस्यापि आपत्तिः तत्रापि काचित् अंतर्भूत क्रियाम् आदाय कर्म संज्ञा अथ च तद कर्म संज्ञकम् उद्देश्य भूतः यः कश्चित् वर्तते संप्रदान संज्ञा भविष्यति अतः अंतर्भूतां क्रियाम् आदाय यत्र कर्म संज्ञा प्रसिद्धा वर्तते अथ च एषाम् अकर्मक धातूनां समभिव्याहारे कर्मत्व एषाम् अकर्मक धातूनां समभिव्याहारे कर्म घटितं वाक्यं कर्म संज्ञकं घटितं वाक्यं लोके प्रसिद्धं वर्तते तत्रैव कर्म संज्ञा तत्रैव सर्वैः अकर्मकैः योगे अंतर्भूतां क्रियाम् आदाय कर्म संज्ञा कर्तव्या न तु समेषां धातूनां समेषां अकर्मकानां धातूनां योगे यतोहि यथा मया उक्तं यदि समेषां अकर्मकानां धातूनां योगे समभिव्याहारे यदि कर्म संज्ञा क्रियते तदा अतिव्याप्तिः एकत्र सूत्रस्य वैयर्थापत्ति एवमेव अधिसिंहस्थासां कर्म इति सूत्रस्यापि वैयर्थापत्ति तत्रापि सिंह धातुः अकर्मकः अकर्मकत्वेन परिगणितः विद्यते अधि तत्र अधिकरणस्य द्योतकः यदि तत्रापि अंतर्भूत क्रियाम् आदाय सिंह धात्वर्थ व्यापारे सिंह धात्वर्थ फले अंतर्भूतां क्रियाम् आदाय कर्मत्वं स्वीक्रियते तद फलस्य यः आश्रयः वैकुंठः वैकुंठीति तस्यापि कर्म संज्ञा भविष्यति
अनया रीत्यैव कर्म संज्ञा भविष्यति सूत्रस्य वै अर्थ्यापत्तिः। अतः अस्माभिः इदमेव उच्यते यद् भर्तृहरिणा यदुक्तं यद् अंतर्भूत क्रियांतरैः सर्वैः अकर्मकैः योगे कर्मत्वम् उपजायते तत्र इयंकारिका मात्र इयंकारिका अकर्मक धातुभिर्योगे देशः कालो भावो अध्वा गंतव्या अध्वा च कर्म संज्ञा इति वक्तव्यम् इति वार्तिक इयंकारिका एतद् वार्तिक प्रत्याख्यान विषया एव वर्तते इति इत्येव स्वीकरणीयम् न तु सार्वभौमिकी इयंकारिका। यतोहि सार्वभौमिकी इयंकारिका वर्तते इति स्वीकारे तत्तद् सूत्रस्य वैयर्थापत्तिः स्यात्। अतः अयमेव विचारः विद्यते अकर्मक धातुभिर्योगे देशः कालो भावो गंतव्य अध्वा च कर्म संज्ञा कर्म संज्ञा च कर्तव्यं कर्म संज्ञा च इति कर्म संज्ञकः इति वाच्यम् एतद् वार्तिक विषये इत्येव उक्त्वा अहमद्य विरमामि। श्वः पुनः समयेन आगमिष्यामि। अथ च अस्मिन् गणे ये आत्मानम् इदानीं नियोजिताः सन्ति तेषां समेषां स्वागतं विधाय अग्रजानाञ्च प्रणामाञ्जलिं समर्प्य विरमामि। धन्यवादाः। नमो नमः।